हरिः ओम। आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतं मर्त्यञ्च हिरण्येन सवितारथेन देवो जाति भुवनानि पश्यन् श्वेतांगं श्वेतवस्त्रं सितकुसुमगणैः पूजितं श्वेतगन्धैः क्षीराब्धौ रत्नदीपैः सुरनरतिलकं रत्नसिंहासनस्थं गौरभिः पाशाङ्कुशाब्जाभयवरदधृतं चन्द्रमौलीन्द्रनेत्रं ध्यायेत् शान्त्यर्थमीशं गणपतिममलं श्रीसमेतं प्रसन्नं विघ्नेश्वराय वरदाय सुरप्रियाय लंबोदराय सकलाय जगद्धिताय नागाननाय श्रुतियज्ञविभूषिताय गौरीसुताय गणनाथ नमो नमस्ते। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। सद्गुरु साईनाथ देवताभ्यो नमः। सायं पूजनार्थे चरणकमलेभ्यो नमः। चन्दनं समर्पयामि चन्दनस्योपरि अक्षतां समर्पयामि। कुलायिनि घृतवती पुरन्धिः स्योने सीदसदने पृथिव्याः अभित्वा रुद्रावसवो गृह्णन्त्विमा ब्रह्मबीभिः सौ भगायाश्विनाध्वर्जु सादयतामिह त्वा हरिद्रादि सकल सौभाग्यमांगलिक द्रव्याणि समर्पयामि। ऋतुकालोद्भव पुष्पं समर्पयामि। सुमाल्यानि सुगन्धीनि मालत्यादीनि वै प्रभो मया नीतानि पूजार्थं पुष्पाणि प्रतिगृह्यताम्। ऋतुकालोद्भव पुष्पं समर्पयामि। सायंकाले नैवेद्यः